ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम नारायण नारायण। अत्र ऐतरेय भाष्ये प्रथमाध्यायो वा द्वितीयो वा प्रथमाध्यायस्य तृतीयखण्डे इति मन्ये। प्रथमाध्यायस्य तृतीयखण्डे द्वादश मंत्रे अंतिमखण्डः भाष्यस्य अंतिमखण्डः अयमेव आवसतः इति त्रिः ब्रूते। मंत्रे त्रिः उक्तं वर्तते। अत्र अर्थः चक्षुर्दक्षिणं प्रथमः, चक्षुः दक्षिणं चक्षुः। दक्षिणचक्षौ वसति इति उपासना काण्डे अस्ति। उपासना काण्डे एवमस्ति, सूर्ये परमात्मा यो अस्ति सो अस्मत् चक्षुषि अपि स एव परमात्मा अस्ति इति उपासना भागे अस्ति। सूर्ये यः परमात्मा स एव अस्मत् चक्षुषि तत्रापि दक्षिणचक्षुषि इत्युच्यते। तत्र भाष्यकारः ब्रूते छान्दोग्य भाष्ये उपासना प्रसंगे दक्षिणचक्षुषि इत्युक्ते चक्षुष्येव अर्थः। किन्तु दक्षिण इति किं? दक्षिणस्य प्राधान्यत्वात् तत् लोकप्रसिद्धं वचनमेव। तत्र तु दक्षिणे दक्षिणचक्षुषि वा वामचक्षुषि वा इति न विशेषः, किन्तु लोके प्रसिद्धत्वात् दक्षिणचक्षुषि इत्युक्तम्। अत्र दक्षिणचक्षुषि इत्युक्ते इन्द्रिये यदा चक्षुषि विद्यमानः सन् पश्यति तदा जागृति वर्तते। जाग्रदवस्थायाम् इन्द्रियैः विषयदर्शनं जाग्रदुच्यते। इन्द्रियैः विषयदर्शनं जाग्रत्। एवं चक्षुर्दक्षिणं प्रथमः। अयं प्रथम आवसतः, प्रथमः वसतिः निवासस्थानम् आत्मनः। प्रथमनिवासस्थानं दक्षिणचक्षुः। अतएव चक्षुः दक्षिणं प्रथमः। द्वितीयं मनोन्तरं द्वितीयः। आन्तरं यन्मनः तत्तु द्वितीयं स्थानं। मनसि विद्यमानः अथवा मनसा तादात्म्यं कुर्वन् स्वप्नं पश्यति। मनसा तादात्म्यं कुर्वन् स्वप्नं पश्यति। एवं हृदयाकाशस्तृतीयः। हृदयाकाशः कः? अव्यक्तमेव। आकाशशब्देन अव्यक्तमुच्यते। आकाशशब्देन अव्यक्तमुच्यते अथवा ब्रह्मापि उच्यते क्वचित्। अतः हृदयाकाशः। हृदये आकाशवत् यदा सर्वनामरूपे विलीनीतः, सर्वनामरूपे विलीनीतः अव्यक्तं भवतः तत् हृदयाकाशः अव्यक्तम्। एवं जागृतावस्था, स्वप्नावस्था, सुषुप्त्यवस्था, तिसृषु अवस्थासु स एव आत्मा संचरति इति अयमावसतः इति उक्तानुकीर्तनमेव। तेषु हि अयम् अन्तिमवाक्यम्। अत्र अयं विचारः प्रवर्तते अनन्तरवाक्यमेव। तेषु हि अयम् आवसतेषु, तेषु स्थानेषु वर्तमानः पर्यायेण आत्मभावेन वर्तमानः। आत्मभावेन इत्युक्ते तत्तत् अवस्थया तादात्म्यं कुर्वन्। आत्मभावेन इत्युक्ते इन्द्रियैः आत्मभावं करोति, मनसा च आत्मभावं करोति, अव्यक्तेन च आत्मभावं करोति। एवं तेन च आत्मभावेन वर्तमानः। आत्मभावेन इत्युक्ते तादात्म्येन, तदभिमानेन वर्तमानः। कथं? पर्यायेण अत्र जीवरूपेण पर्यायेणैव गच्छति। यदा जागृति वर्तते न स्वप्ने। अब्बा क्षणं तिष्ठः, अयं गच्छेत्। ಆ ಮುನ್ಸಿಪಾಲಿಟಿ
ಅದು ನೋಡಿ, ಮುನ್ಸಿಪಾಲಿಟಿ ಮೈಕ್ ಬಂದ. ಹಾಗಾಗಿ ಈ ಸೌಲಭ್ಯವನ್ನ ಬೇರೆ ನಾಗರಿಕರಿಗೂ ವಿಸ್ತರಿಸಬಹುದು. ಮೂರನೇದಾಗಿ ನಾವು ಕಸನ ಎಲ್ಲಂದರಲ್ಲಿ ಬಿಸಾಡುವುದನ್ನ ನಿಲ್ಲಿಸಬೇಕು. ಈ ರೀತಿ ಮಾಡದೆ ಇದ್ರೆ ದುರ್ನಾತ ಹರಡುತ್ತೆ. ಸೊಳ್ಳೆ, ನೊಣ, ಕ್ರಿಮಿಕೀಟ ಇವುಗಳ ಹೆಚ್ಚಿ ರೋಗ ರುಜಿನ ಹರಡುತ್ತೆ. ನಾಲ್ಕನೇದಾಗಿ ತ್ಯಾಜ್ಯದ ಉತ್ಪಾದನೆ ಕಡಿಮೆ ಮಾಡೋದು. ಅದ್ಹ್ಯಾಕ್ ಸಾಧ್ಯ ಅಂದ್ರೆ ನೋಡಿ, ನಮಗೆ ಬೇಕಾಗುವ ಪ್ರಮಾಣಕ್ಕಿಂತ ಹೆಚ್ಚಾಗಿ ತರಕಾರಿ ಮುಂತಾದ ಪದಾರ್ಥಗಳನ್ನು ಕೊಂಡ್ಕೊಂಡ್ರೆ ಹೆಚ್ಚಿಗೆ ಇರೋದನ್ನ ಬಳಕೆ ಇರೋದ್ರಿಂದ ಅವುಗಳು ಕೊರತೆ ಜಾಸ್ತಿ ಆಗುತ್ತೆ. ಅಸ್ತು. ಸೊ ಇದೇನು ಪರ್ಯಾಯೇಣ ವರ್ತಮಾನ. ದಟ್ ಪರ್ಯಾಯೇಣ ಶಬ್ದ ವರ್ತಮಾನೇನ ಸಂಯುಜ್ಯೇತ. ಪರ್ಯಾಯೇಣ ವರ್ತಮಾನ पर्यायेण एव अस्ति, किमपन्यदस्ति तत्र? पर्यायेण आत्मभावेन वर्तमानः. तत्र एवं तिस्रूः अपि अवस्थाः अनुभवन् कथम् अनुभवति? स्वाभाविक्या अविद्यया. अविद्यया ನನಗೆ ಇಲ್ಲಿ ಶಬ್ದ ಅಪ್ಪ, ಭಯಂಕರ ಶಬ್ದ. ಸ್ವಾಭಾವಿಕ್ಯ ಅವಿದ್ಯೆಯ ದೀರ್ಘಕಾಲಂ ಗಾಢಂ ಪ್ರಸುಪ್ತಃ. ಅವಿದ್ಯಾಸುಪ್ತಿ ಅವಿದ್ಯಾನಿದ್ರಾಂಗತಃ ಅವಿದ್ಯಾಂ ನಿದ್ರಯಾ ತುಲಯತಿ. ಏವಮೇವ ಅವಿದ್ಯಾ ಯದ್ಯಪಿ ಸ್ವಾಭಾವಿಕಿ किन्तु निद्रया तुलयति. यथा निद्रांगतो भवति एवमेव गाढ़ं प्रसुप्तः दीर्घकालं प्रसुप्तः. दीर्घकालमित्युक्ते न तु अत्र कालः काले तात्पर्यं नास्ति अत्र. कुतः इति चेत् कालानुभवः एव अविद्याकल्पितः. कालानुभव एव अविद्याकल्पितः. अनाद्यनन्तकालेषु काले वर्तते. अनाद्यनन्तकाले जीवः पुनः पुनः जायमानः, पुनः पुनः म्रियमाणः, एवं पुनः पुनः जन्ममरणे प्राप्नुवन् जीवति अनादिकालात्. अनादिकालात् इत्युक्ते अनादि इत्येव अर्थः. एवम् अविद्यया दीर्घकालं गाढं प्रसुप्तः स्वाभाविक्या विद्यया एवं न प्रबुध्यते. न प्रबुध्यते इत्युक्ते जीवः निद्रांगतः प्रसुप्तः न जानाति. किं पुनरपि उच्यते कथं न प्रबुध्यते? अनेकशतसहस्र अनर्थसन्निपातज दुःखमुद्गराभिघातानुभवैरपि. अब्बा, अनेक मुद्गर अभिघातान् अनुभवति. अभिघात इति ताडनम्. अभिघात इत्युक्ते ताडनं पीडनम् इति. मुद्गरैः ताडितोपि एतादृश अविद्यातः न जागर्ति. अयं विशेषः. लौकिकविद्यातः पीडितः ताडितः हस्तेन पीडितो वा ताडितो वा जागर्त्येव, निद्रां मुञ्चति. किन्तु इयं स्वाभाविकी अविद्यानिद्या एतादृशी अनेक दुःखान्, सांसारिक दुःखान् अनुभवन्नपि न जागर्ति. अनुभवन्नपि न जागर्ति. दुःखानि जनाः दुःखानि अनुभवन्ति. पश्य, समस्त सर्वत्र लोके बहूनि दुःखानि अनुभवन्ति. तथापि संसारात् संसारमिदं स्वप्नतुल्यः स्वप्नः एव इति मत्वा एतस्मात् न जागर्ति, न प्रबुध्यते. आत्मानं जीवभावं परित्यज्य देहेन्द्रियमनस्सु अभिमानं परित्यज्य आत्मभावेन न तिष्ठति. निद्रांगतः एव भवति. दुःखम् अनुभवन्नपि निद्रायामेव वसति. दुःखम् अनुभवन्नपि स्वप्ने एव वर्तते इति. न प्रबुध्यते अनेकशतसहस्र अनर्थसन्निपातज. दुःख
दुःखं कथमस्ति मुद्गर अभिघातवत् दुःखम् एकैकमपि दुःखं मुद्गर इति जानासि ಆಯ್ದ ವಿಶೇಷ ಅಂದರೆ ಸುತ್ತಿಗೆ ಮುದ್ಗರ ಹೇಳ್ತಾರೆ ಹ್ಯಾಮರ್ ಐತಿ ಸೊ ಮುದ್ಗರ ಅಭಿಘಾತ ತೋ ಮುದ್ಗರಸ್ಯ ಅಭಿಘಾತ ರೂಪ ಅನುಭವೈಃ ಮುದ್ಗರಾಭಿಘಾತ ಅನುಭವಃ ಮುದ್ಗರಪಾತಃ ಅಭಿಘಾತಃ ಅಥವಾ ಮುದ್ಗರಪಾತಃ ಮುದ್ಗರಪಾತಸದೃಶಃ ದುಃಖಂ ಭವತಿ दुःखानि बहूनि मुद्गरपातवत् भवन्ति तादृश दुःखानि अनुभवन्नपि न जागर्ति ते कति सन्ति तादृश दुःखानि बहूनि सन्ति अनेक शतसहस्र अनर्थसन्निपातजानि तानि दुःखानि अनेक शतसहस्र न तु एकं वर्तते शतसहस्र इत्युक्ते लक्ष शतसहस्रमिति लक्षमेव अनेक शतसहस्र नित्य अनेक लक्ष अनर्थसन्निपात अनेक लक्ष अनर्थाः सन्ति अनर्थैः सन्निपातोऽपि भवति सन्निपातं जानासि सन्निपातज्वरे दुःखम् अनुभवन् स्वप्नवत् किमपि पश्यति जल्पति किमपि सन्निपातज्वरे स्वप्नं पश्यन् सन्निपातमित्युक्ते स्वप्न एव सन्निपातज दुःखं सन्निपातदुःखमित्युक्ते सन्निपातवत् तादृश ज्वरग्रस्तः ज्वरपीडितः सन्निपातज्वरपीडितः किञ्चित् मनसा जल्पति किञ्चित् आक्रोशति एवं सर्वं करोति तादृश सन्निपातजन्य दुःखानि कथं भवन्ति मुद्गरपातवत् भवन्ति मुद्गरपातवत् अत्यन्तपीडाकराणि दुःखानि अनुभवन्नपि न प्रबुध्यते पश्य कुतः न प्रबुध्यते सामान्यतः जनः लौकिकनिद्रायां गतः आहूतः उच्चैः स्वनाम्ना आहूतः जागर्ति अथवा उच्चशब्देनापि जागर्ति शब्दं दुन्दुभिशब्देन जागर्ति अथवा हस्तेन स्पृष्टः जागर्ति कदा हस्तेन पीडितः इत्युक्ते पिण्डितः हस्तेन पिण्डितोपि जागर्ति हस्तं पिण्डितश्चेत् जागर्ति अतः ताडितोपि जागर्ति किन्तु अयं बहु ताडनम् अनुभवन्नपि कुतो न जागर्ति अत्र पश्य लौकिकनिद्रायां पीडनं तु जाग्रदवस्थातः दीयते एवं किल जाग्रदवस्थातः पीडनं दीयते इति स्वप्नं त्यक्त्वा जाग्रदायाति किन्तु अत्र संसाररूपनिद्रायां यानि ताडनानि पीडनानि अनुभूयन्ते तानि सर्वाण्यपि स्वप्नान्तर्गतान्येव सर्वाण्यपि स्वप्नान्तर्गतानि निद्रया अविरुद्धानि स्वप्नान्तर्गतानि निद्रया अविरुद्धानि यानि दुःखानि निद्राविरोधकानि संसार अविद्याविरुद्धानि चेत् अविद्यां नाशयित्वा तद्दुःखम् अविद्यामेव नाशयित्वा जागरयति अविद्यां नाशयित्वा जागरयति किन्तु एतानि दुःखानि अविद्यान्तर्गतानि एव अविद्याजन्यान्येव अविद्याजन्यानि इत्युक्ते अविद्यानिमित्तमेव एतानि दुःखानि अनुभूयन्ते एतानि दुःखानि अविद्याविरोधानि न भवन्ति अत एव न जागर्तुं शक्नोति अत एव उच्यते तेषु हि पुनरपि तद्वाक्यमेकवारं पठामि तेषु हि अयम् आवसतेषु पर्यायेण आत्मभावेन वर्तमानः किं निमित्तम् अविद्यानिमित्तम् अविद्यया
दीर्घकालं गाढं प्रसुप्तः स्वाभाविक्या अविद्यया इति स्वाभाविक्या इति अविद्याशब्दस्य विशेषणं स्वाभाविक्या विद्यया स्वाभाविक्या अविद्यया दीर्घकालं गाढं प्रसुप्तः अविद्यया प्रसुप्तः इत्युक्ते अविद्या निद्रया तुलयति अविद्यां स्वाभाविक अविद्यारूप निद्रया दीर्घकालं प्रसुप्तः तत्र दीर्घकालं प्रसुप्तः सन् तत्र स्वप्नम् अनुभवति तिसृषु अपि अवस्थासु आत्मभावेन इत्युक्ते तादात्म्यं कुर्वन् तादात्म्येन पर्यायेण वर्तमानः पर्यायेण इत्युक्ते क्रमेण जागरदनन्तरं सुषुप्तिः सुषुप्तेरनन्तरं स्वप्नम् इति क्रमेण इति जीवदृष्ट्या उच्यते यद्यपि आत्मदृष्ट्या नास्ति जीवदृष्ट्या क्रमेण इति भाति क्रमेण अवस्थाः अनुभवामि इति मन्यते जीवः अतएव तद् लोकदृष्टेरनुवादोऽयं वस्तुतः अवस्थानां क्रमो नास्ति इति गतपाठे उक्तो मया अवस्थानां क्रमो नास्ति कुतः क्रमः कालमपेक्षते कालः अवस्थान्तर्भूतः एव कालो अनुभूयते कालः जाग्रति अनुभूयते स्वप्ने अनुभूयते सुषुप्तौ तु काल एव नास्ति किन्तु कालः अवस्थानां मध्ये अवस्थानां संयोजकरूपेण कालो नानुभूयते कालो नास्ति यो हि कालः अनुभूयते स अवस्थान्तर्भूतः एव स्वप्ने वा जाग्रति वा प्रमात्रा अनुभूयते अवस्थान्तर्गतपदार्थानां सम्बन्धेषु अवस्थान्तर्गतपदार्थानां क्रमरूपेण कालः अनुभूयते किन्तु अवस्थावस्थयोर्मध्ये जाग्रत्स्वप्नयोर्मध्ये कालो नास्ति जाग्रदवस्था समाप्ता स्वप्नोपि स्वप्नः नोत्पन्नः स्वप्नः नारब्धः जाग्रत्तु समाप्तः इति अनयोर्मध्ये कः कालः अस्ति पश्य अवस्थावस्थयोर्मध्ये अस्ति कश्चन कालः अतएव अवस्थाः कालेनानुभूयन्ते यद्यपि क्रमवद् भान्ति क्रमेण यद्यपि तेषु क्रम इव भाति तत्तु जाग्रदवस्था दोष एव जाग्रदवस्था दोषादेव क्रमं मन्यते अवस्थासु क्रमं मन्यते यद्यपि तथापि वस्तुतः क्रमो नास्ति एतत्तु विस्तरेण अग्रे वक्ष्यामः अथवा पूर्वमपि उक्तम् एतावान् संक्षेपेण एतावता संक्षेपेण अलम् एवं पर्यायेण इत्युक्ते लौकिकदृष्ट्या लोकः इत्युक्ते जनः लोकशब्दस्य अर्थः जनः लोकशब्दस्य अर्थः लोकोऽपि अस्ति लोक इत्युक्ते मनुष्यलोकः स्वर्गलोकः इत्यादि अत एव अमरकोशे उक्तं लोकस्तु भुवने जने इति लोकशब्दस्य अर्थः भुवनं जनः लोकशब्दस्य अर्थः जनः मनुष्यः लोकशब्दस्य अर्थः भूलोकः मनुष्यलोकः इत्यादि लोक स्वर्गलोकः पितृलोकः इत्यादि लोकः लोकशब्दस्य भुवनमप्यर्थः मनुष्योऽपि अर्थः यत्र यत्र लोकः उच्यते मनुष्याणाम् अनुभवः इति गन्तव्यं लोकानुभवः लोकप्रसिद्धः इत्युक्ते जनेषु प्रसिद्धः इत्यर्थः सर्वलोकप्रसिद्धः इत्युक्ते सर्वजनेषु प्रसिद्धः इत्यर्थः लोकशब्दस्य अर्थः सोसैटी इति न्यूस् पेपर् इति टीवी प्रसारेषु दृश्यते तथा प्रसार्यते इति नार्थः लोक इत्युक्ते मनुष्यः सर्वमनुष्याणाम् अनुभवे अस्ति सर्वमनुष्याणाम् अनुभवे तिष्ठति इत्यर्थः अत एव सर्वलोकप्रसिद्धः अत्र लौकिकदृष्ट्या लौकिकानाम् अनुभवः एवमस्ति इति तद्दृष्ट्या उच्यते पर्यायेण वर्तमानः आत्मभावेन तिसृषु अपि अवस्थासु वर्तमानः गाढं सुप्तः एवं अविद्या स्वाभाविक अविद्यानिद्रायां गाढं सुप्तः
అనేక దుఃఖాని అత్యంత పీడాకరాణి దుఃఖాని ముద్గరపాత సదృశాని దుఃఖాని అనుభవన్నపి న ప్రబుధ్యతే. ఏవం కిల. అనంతరం అనేన 12 समाप्तः. अतः 13 मंत्रं पठामि. सजातो भूतान्यभिव्यैख्यत् किमिहान्यं वा वदिशदिति स एतमेव पुरुषं ब्रह्म ततमपश्यत् इदमदर्शमीति अदर्शमिति अदर्शम् अत्र मी इति दीर्घः न भवेत् इति मन्ये. दोषः अस्ति. अनुस्वारः कुत्र? ओ इतीम् ईं भवेत्. सत्यम्. ईमिति मकारो भवेत्. मकारेण भाव्यं किन्तु पूर्वदीर्घः न भवेत्. इदमदर्शमिति इति ह्रस्वो भवेत्. एवं किल. आदिम इकारः ह्रस्वो भवेत्. द्वितीय इकारानन्तरं मकारो भवेत्. एवं किल. इदमदर्शमितिमिति तत् प्लुतसंख्या अस्ति किम्? तत् 3 संख्या प्लुतं सूचयति. 3 इति संख्यात्रयमस्ति. तत् प्लुतं सूचयति. मात्रां सूचयति. अत्राप्यस्ति. सत्यं. मात्रां सूचयति. इतीम् अस्तु. आदिमतु इदमदर्शमि इति ह्रस्वेन भाव्यं. मि इदम् अदर्शम् इति ईम् इति ईम् इति किमपि अर्थं सूचयति. तत् वैदिकप्रयोगः. भाष्ये वक्ष्यामि. सजातो भूतान्यभिव्यैख्यत् मन्त्रार्थम् अन्वयञ्च पश्यामि. सः जातः, सः परमेश्वरः एवं प्रविश्य. जातः इत्युक्ते प्रविश्य. आदौ जगत् सृष्ट्वा, जगति विविधलोकान् सृष्ट्वा, पंचभूतानि विराट पुरुषं सृष्ट्वा, ततः तेषाम् इन्द्रियाणि देहादिकं सृष्ट्वा, मनः सृष्ट्वा, स्वयमेव च तत्तत् शरीरेषु जीवरूपेण प्रविश्य च सः परमेश्वरः एवं प्रविश्य जीवरूपेण जातः सन्. जातः इत्युक्ते सर्वत्र जातशब्दः जन्मार्थे न गृहीतव्यः. ईश्वरः जीवरूपेण न जायते. जीवरूपेण भाति अविद्यया. कुतः? जीवस्य अनादित्वात्. जीवस्य जन्म भारतीयदर्शनेषु न कुत्रचित् जीवस्य जन्म उच्यते. पश्यसि. द्वैतिनो वा अद्वैतिनो वा विशिष्टाद्वैतिनो वा शैवे वा आर्यसमाजिनो वा सर्वेपि जीवम् अनादिमेव मन्यन्ते. कुतः इति चेत् यो अनादिः स एव अनन्तो भवितुमर्हति. जीवः यो विवेकानन्दैरपि तत्र किमुच्यते? विश्वमतसम्मेलने सम्मेलनमुच्यते, समारोहः उच्यते. विश्वमतसम्मेलने अमेरिकायाम् एवमेव उक्तं. यदि जीवः जायते अवश्यं नश्यति. जातस्य मरणं ध्रुवम् इति अस्माकं नियमः. यः पदार्थः काले जायते स अवश्यं काले एव नश्यति. यः अनादिः स एव अनन्तः स्थातुं शक्नोति. अनादिरित्युक्ते आदिरहित एव अनन्तं स्थातुं शक्नोति. अत एव जीवः परमात्मना अनन्यो न वा अत्र मतभेदो अस्ति भारतीयदर्शनेषु.
ಕೇಚನ ಜೀವಃ ಸ್ವರೂಪೇಣ ಬ್ರಹ್ಮೈವ ಇತಿ ಮನ್ಯಂತೆ ಯಥಾ ಅದ್ವೈತಿನಃ ದ್ವೈತಿನಸ್ತು ಜೀವಃ ಈಶ್ವರಾತ್ ಯದ್ಯಪಿ ಭಿನ್ನಃ ತಥಾಪಿ ಸರ್ವಮತೇಷು ಭಾರತೀಯದರ್ಶನೇಷು ಮತ ಇತ್ಯುಕ್ತೆ ದರ್ಶನಂ ಸರ್ವಭಾರತೀಯದರ್ಶನೇಷು अस्मिन् विषये ऐकात्म्यम् अस्ति एकमतमस्ति ऐकात्म्यम् इत्युक्ते एकमतमस्ति कस्मिन् विषये जीवस्तु अनादिः ईश्वरेणापि न सृज्यते चैतन्यभूतत्वात् जीवस्य चैतन्यरूपत्वात् चैतन्यं न केनचित् स्रष्टुं शक्यते तत् स्वभावसिद्धः चैतन्यं तु नित्यसिद्धः स्वतः सिद्धः कदाचित् देहेन्द्रियादिसम्बन्धेन दुःखम् अनुभवेत् संसारो नाम दुःखं जन्ममरणादिकं दुःखं जन्म इत्युक्ते देहसम्बन्ध एव जननं देहवियोगः एव मरणम् इति देहसम्बन्ध एव जननं देहवियोगः एव मरणं देहसम्बन्धे लोकविशेषं प्राप्नोति तेन स अनुभवविशेषान् अनुभवति सुखदुःखादीन् अनुभवति तेन देहेन सम्बन्धे वियोजिते सति तल्लोकात् सम्बन्धः लुप्यते यल्लोकसम्बन्धि देहेन सम्बन्धो भवति तेन देहेन वियोजिते सति स लोकसम्बन्धोऽपि नश्यति तृट्यति तेन लोकान्तरं गच्छति लोकान्तरगमनं कथं गच्छति देहान्तरधारणमेव लोकान्तरगमनम् अत्र पश्य लोकान्तरगमनम् इत्युक्ते केवलं चलन् गच्छति किं तत्र लोकान्तरगमनं नाम देहान्तरधारणं यदा देहान्तरं धारयति तद् लोकान्तरम् अनुभवति अत एव क्षणमात्रेणैव सङ्कल्पमात्रेण लोकाल्लोकं गच्छति मनुष्यलोकात् पितृलोकगमनं पितृलोकात् स्वर्गलोकगमनं लोकाल्लोकं यथा नारदादयः ऋषयो गच्छन्ति कथं लोकाल्लोकं गच्छन्ति तत्र लोकलोकयोर्मध्ये देशः कालः अस्ति किम् प्रत्ययभेदः ते सर्वेपि मानसलोकाः ते सर्वेपि मनोगतलोकाः इत्युक्ते प्रत्ययः एकः लोकः प्रत्ययान्तरं लोकान्तरं प्रत्ययात् प्रत्ययं गच्छति तावदेव प्रत्ययात् प्रत्ययं मनसः वृत्तितः वृत्तिं गच्छति वृत्त्यन्तरं गच्छति लोकात् लोकान्तरगमनं नाम प्रत्ययात् प्रत्ययान्तरम् एकस्मिन् प्रत्यये स्थित्वा लोकमेकम् अनुभवति तत् प्रत्ययमुत्सृज्य प्रत्ययान्तरं चिन्तयन् प्रत्ययान्तरं कुर्वन् लोकान्तरम् अनुभवति एवमेव किल प्रत्ययान्तरं कुर्वन् लोकान्तरं गच्छति येनेन अत एव उच्यते शास्त्रेषु सङ्कल्पमात्रेण लोकान्तरं गच्छति जनाः नावगच्छन्ति सङ्कल्पमात्रेण कथं गच्छति सङ्कल्पमात्रेण इति जनाः पृच्छन्ति सङ्कल्पमात्रेण लोकान्तरं कथं गच्छति अत एव ईश्वरः अथवा देवाः वा परमात्मा वा क्षणमात्रेण सङ्कल्पमात्रेण लोकान्तरं गच्छति कथं सर्वेपि लोकाः मनः प्रत्ययरूपाः कल्पिताः चैतन्यात्मनि यथा जागृत्सृज्य स्वप्नमेकं लोकं मन्यस्व स्वप्नः एकः लोकः जागृति अन्यो लोकः एवं जाग्रदवस्थातः स्वप्नगमने कियान् कालः अपेक्षितः अस्य इमं लोकं जाग्रल्लोकमुत्सृज्य लोकान्तरगमनं नाम स्वप्नवत् स्वप्नगमनाय मध्ये कियान् देशो अस्ति कियत् दूरमस्ति दूरं नास्ति कालोऽपि नास्ति अनपेक्षितः तर्हि सङ्कल्पमात्रेण स्वप्नं पश्यति एवमेव यथा स्वप्नं सङ्कल्पमात्रेण पश्यति सङ्कल्पत्यागेनैव त्यजति जागृदपि तथैव सङ्कल्पमात्रेण जागृदायाति
यथा अधुना पश्य, अधुना यथा वयं जाग्रदवस्थाम् अनुभवामः, जाग्रत् प्रत्ययः एव, प्रत्ययमिमं त्यक्त्वा सुषुप्तिं गच्छति। जाग्रत् प्रत्ययत्यागेनैव खलु सुषुप्तिं गच्छति। पुनः जागृति आयाति इत्युक्ते को अर्थः? पुनः जाग्रत् स्वप्न जाग्रत् प्रत्ययं करोति, पुनः जाग्रत् प्रत्ययं कृत्वा जाग्रदवस्थाम् अनुभवति, जाग्रत् प्रत्ययं त्यक्त्वा जाग्रदवस्थां त्यजति। एवम् अवस्थातः अवस्थान्तरगमनं नाम प्रत्ययस्य परिवर्तनमेव, लोकात् लोकान्तरगमनं नाम। अत एव यथा लोकात् लोकान्तरगमनं नाम देहान्तरधारणम् अथवा प्रत्ययान्तरकरणमेव, अन्यं प्रत्ययं करोति, तावदेव। अस्तु नाम अत एव जीवः न जायते, चैतन्यं कुत्रचिदपि न जायते, चैतन्यं विविधप्रत्ययान् धारयति। प्रत्ययमित्युक्ते रूपं, विविधरूपाणि धारयति, तत्तत् रूपसापेक्षः इन्द्रियमनोभिः अन्यानपि पदार्थान् पश्यति। अस्तु नाम स अत्र स जातः, जातः इत्युक्ते स जातः सन् भूतानि अभिव्यैख्यत्, सन् भूतानि अभिव्यैख्यत् इत्युक्ते अभिमुखेन तादात्म्येन व्याकरोत्। सः जीवरूपेण जायते, भूतानि अपि अभिव्यैख्यति इति विचित्रं पदं व्याकरोति इति। तत् भाष्ये द्रक्ष्यामः। तादात्म्येन वैख्यत, आभिमुख्येन, तादात्म्येन व्याकरोत्। व्याकरणं कथं करोति? व्याकरणं जानासि, व्याकरणम् इत्युक्ते विविधरूपेण सर्जनमेव। नानारूपसृष्टिः व्याकरणमुच्यते। नानारूपेण सृष्टिः व्याकरोति। नानापदार्थरूपेण देहेन्द्रियादिरूपेण आत्मानमेव सृजति, अभिमुखेन तादात्म्येन। नानारूपाणि तादात्म्यं कुर्वन् व्याकरोति, विविधरूपान् सृजति। उक्तवांश्च अहम् इह मत्तः अन्यः किम् अस्ति इति वावदिशत्। आदौ नामरूपाणि सृष्ट्वा किमहं किमिह अन्यं वावदिशदिति अत्र पदानि लुप्तपदानि सन्ति इति भाष्यकारैः योजयितव्यमस्ति। बृहदारण्यके एतत् किञ्चित् स्पष्टतया उक्तमस्ति। आदौ जगत् सृष्ट्वा, जगत् कथं सृजति? प्रत्ययमात्रं। सृष्टिः कथं जायते? आदौ अहम् इति प्रत्ययो जायते। आदिमप्रत्ययः यथा सुषुप्तितः जायते किञ्चित् प्रपञ्चप्रज्ञा जायते, जागृत प्रज्ञा जायते। तत्र अहम् इति अहं शब्दमात्रमुदेति, अहम् इति सामान्य अहमिति। स उक्तवांश्च अहम् इति मत्त अन्यं किमस्ति इति वावदिशत्। आदौ अहमेव अस्ति, अहमित्युक्ते सामान्यप्रज्ञा इति। अहमित्युक्ते अत्र अहमिति पश्य, प्रमातृप्रमेयभेदरूपप्रज्ञा नास्ति, सामान्यप्रज्ञा अस्ति। कथं तत्? सामान्यतया लौकिकप्रज्ञा प्रमातृप्रमेयभिन्नमेव अनुभूयते, भिन्नमेव भाति। प्रमेयरहितं प्रमातृमात्रं प्रज्ञा भवति किम्? प्रमेयरहितं प्रमातृमात्रं। किन्तु अत्रोच्यते अहं प्रत्ययः अस्ति। बृहदारण्यकेपि एवमेव अस्ति। अहं प्रत्ययः जायते, तत्र इदं प्रत्ययो नास्ति, इदं प्रत्ययरहितः अहं प्रत्ययमात्रं। सुषुप्तौ अहं प्रत्ययरहितं शुद्धचैतन्यमेव वर्तते, शुद्धचैतन्यम् अद्वितीयं चैतन्यं। जाग्रति आदिमप्रत्ययः अहमेव भवति, इदं रहितः अहं कदाचिदपि न भवति। तर्हि अत्रास्ति रहस्यम्। एवं पश्य, अस्माकं लौकिकानुभवं पश्य। निद्रागमनसमये
अनुभवः कीदृशो भवति पश्य। निद्रां गच्छति चेत् दीपं निर्वापयति, विद्युद्दीपं दीपं निर्वापयति, सर्वत्र तमः आवृतो भवति, शय्याङ्गतः चक्षुर्निमीलयति, चक्षुर्निमील्य निद्रार्थं किं कुरुते? आदौ चक्षुर्निमीलयति, आदौ जाग्रत् प्रपञ्चं न पश्यति, यदा दीपं निर्वापयति, अनन्तरं चक्षुर्निमीलयति, तदा चक्षुरिन्द्रियाणि कार्यं न कुर्वन्ति, इन्द्रियाणि कार्यं न कुर्वन्ति, अनन्तरं मनः यदा चिन्तयति तदापि निद्रा नायाति। मनसा विविधचिन्तनानि अपि उत्सृजति, चिन्तनानि अपि उत्सृजति, उत्सृज्य त्यक्त्वा किं करोति? केवलम् आत्मानं चिन्तयति। तदा किं भवति? अहमस्मि इत्येव प्रत्ययो भवति। अहमस्मि स्वकीयदेहगत विविध अवयवानामपि भेदज्ञानं न भवति। अत्र हस्तो अस्ति, अत्र पादः अस्ति, अयं हस्तः अयं पादः इति हस्तपादादीनां भेदो न भवति। निद्राङ्गमनकाले हस्तपादादिषु भेदो न भवति, सर्वमपि शरीरम् एकप्रत्यय एव भवति, एकाकारं भवति, सर्वे अपि देहावयवाः एकाकारं प्राप्नुवन्ति, तदा एक एव प्रत्ययः भवति। तदा पश्य, तदा किञ्चित् अहमिव प्रत्ययो भवति, इदं प्रत्ययो नास्ति। अनुभवो अस्ति न वा? तत्र केवलमहं प्रत्ययः अस्ति। इदं प्रत्यय इत्युक्ते तत्रापि सूक्ष्मतया दृष्टे सति तस्मिन् एकस्मिन्नेव प्रत्यये अहं प्रत्ययोप्यस्ति, इदं प्रत्ययोप्यस्ति। तदेव अहं, तदेव इदं च। अहम् इदं प्रत्यययोः अत्यन्त सामीप्यम् आगतं। स एव प्रत्ययः अहं रूपः, स एव प्रत्ययः इदं रूपः। अहं प्रत्यय इदं प्रत्यययोः अत्यन्तसन्निहितसंयोगः तत्र अनुभूयते। कुतः इति चेत् इदं प्रत्ययेन विना केवलहं प्रत्ययः न केनचित् अनुभूयते। अत एवं मन्तव्यं। किन्तु लौकिकाः मन्यन्ते अहं प्रत्यय एव अस्ति, इदं नास्ति इति। एतादृश अनुभवः सविकल्पसमाधौ अपि अनुभूयते। सविकल्पसमाधौ जनाः प्रपञ्चपदार्थान् उत्सृज्य, प्रपञ्चचिन्तनमुत्सृज्य केवलम् अहं प्रत्यय अस्मिता इति योगशास्त्रे अस्मिताप्रत्ययम् आश्रित्य ध्यानं करोति। अहं प्रत्ययम् आश्रित्य अहम् इति अस्मिताप्रत्ययम् आश्रित्य ध्यानं करोति। अस्मितागत इत्युक्ते अहम् इति प्रत्ययम् आश्रित्य तत्रैव मनः चिन्तयन्, तदेव ध्यायन् तिष्ठति। तत्रापि अहं प्रत्ययं कथं चिन्तयति? अहं प्रत्ययं विषये भवति। तत्र अहम् इदमिति प्रत्यययोः भेदो नास्ति, द्वौ अपि एकप्रत्यय एव। अत एव तत्रैव इदम् अंशोऽपि अस्ति, अहम् अंशोऽपि अस्ति। यदा इदम् अहम् इति अंशभेदो नास्ति, सुषुप्तिरेव भवति। प्रत्ययः न तिष्ठति। एकस्मिन्नेव प्रत्यये अहमंशः इदमंशः अंशद्वये सत्येव प्रत्ययो भवति। अंशद्वय अभावे प्रत्ययः एव न तिष्ठति, केवलं सुषुप्तिरेव भवति। अत एव सविकल्पसमाधौ तत्र अहं अस्ति नाम तत् योगशास्त्रस्य विस्तरः अनपेक्षितः। तत्र अहम् इति बृहदारण्यके एवम् उच्यते, हिरण्यगर्भः आदौ अव्यक्तात् जातः हिरण्यगर्भः आदौ किं मन्यते? अहम् इति प्रत्ययम् अहम् इति मन्यते।
अहमिति मत्वा अनन्तरं जगत् सृजति इति तत् अहं प्रत्ययादेव अहं प्रत्यय इत्युक्ते अहम् इदम् इति सम्मिलितरूपयो प्रत्ययः संयुक्तरूपयो अनुभवः अस्ति तादृश अनुभवात् विस्तरेण जगत् जायते विस्तरेण जगद अनुभवति नानात्वम् अय्यो टाइम आयतप्ಪ ನೀವು ಹೇಳಲೇ ಇಲ್ಲ आयतु समयो जातः तर्हि इति अत्रैव समापयावः श्वो अनुवर्तिष्यामः समय ನೋಡಬೇಕಿತ್ತು ओके सो उक्तवान् च अहमिति मत्तः अन्यः किमस्ति इति च मत्तः अन्यः किमस्ति इति चिन्तयति अहम् एक एव अस्मि मत्यः अन्यः किमस्ति किमः अन्यं इति वावदिशत् इति अवोचत् अनन्तरम् एतदनन्तरवाक्यं श्वो वक्ष्यामः ओम शान्तिः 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 हरिः ओम श्रीगुरुभ्यो नमः हरिः ओम तत्सत् ओम नारायण।